अमरकोशः नाम लिङ्गानुशासनं प्रथमं काण्डम् अथ नाट्यवर्गः शरदर्षभगान्धारषड्जमध्यमथैवताः पञ्चमश्चेत्यमी सप्ततन्त्री कण्ठोत्थिता स्वराः काकलीतु कले सूक्ष्मे स्वनौतु मथुरा स्फुटे कलो मन्द्रस्तु गम्भीरे तारोत्युच्चैस्त्रयस्त्रिषु ऋणामुरसि मध्यस्थोद्भाविंशतिविधो ध्वनिः समन्द्रः कण्ठमध्यस्थस्तारशिरसि गीयते समन्वित स्वेकदारो वीणा तु वल्लकी निबन्धी साधु तन्त्रीभिः सप्तभिः परिवादिनी कृतं वीणादिकं वाद्यमानद्धं रजाधिकं वंशाधिकं सुषिरं कांस्यतालादिकं गणं यदुर्विधमिदं वाद्यं वादित्रातोद्यनामकं मृदङ्गामुरजाभेदा सङ्ख्यालिङ्ग्योऽर्थकास्त्रयः स्यादिश पटहोढक्काभेरीस्त्रीदुन्दुभिः पुमान् आणकः पटहो स्त्री स्यात् कोणो वीणादिवादनम् वीणादण्डप्रबालस्यार्कगुपस्तु प्रसेवकः कोलम्बकस्तु कायोऽस्य उपनाहो निबन्धनं नाट्यप्रभेदादमडुबड्डुडिण्डिमजर्झराः मद्दलपणवोनेश नर्तकीलासिके समे विलम्बितं धृतं मध्यं तत्त्वमोघो खणं क्रमात् तालः कालक्रियामाणं लयस्सामिमथा स्त्रियान् ताण्डवं नटनं नाट्यं रास्यं नृत्यं च नर्तने गौर्यत्रिकं नृत्यगीतवाद्यं नाट्यमिदं त्रयं भृगुंसश्च भ्रूगुंसश्चेति नर्तकः स्त्रीवेषधारी पुरुषो नाट्योक्तौ गणकाजुका भगिनीपतिरावुत्तो भावो विद्वानसापुकः जनको युवराजस्तु कुमारो भर्तृतारकः राजा भट्टारको देवस्तत्सुता भर्तृदारिका देवी कृताभिषेकायामिता इतरासु भट्टिनी ब्रह्मण्यमवध्योक्तौ राजश्यालस्तु राष्ट्रियः अम्बा माता सफला स्यात् वासुरार्यस्तु मारुषः हत्तिका भगिनी ज्येष्ठा निष्ठा निर्वहणे समे हण्डे हञ्जे हलाह्वाने नीचां चेटीं सखीं प्रति राजा भट्टारको देवः तत्सुता भर्तृदारिका देवी कृताभिषेकायामितरासुतु भट्टिनी अब्रह्मण्यमवध्योक्तौ राजश्यालस्तु राष्ट्रियः अम्बा माता थपाला स्यात् वासुरार्यस्तु मारिषः अत्तिका भगिनी ज्येष्ठा निष्ठा निर्वहणे समे हण्डे हञ्जे हलाह्वाने नीचां चेटीं सखीं प्रति शान्ति मन्त्रं वदति वा? आचार्य सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु आचार्य सोमवासरे मेलिष्यामः।